मतः किं जपनमुच्यते जन्तुरी जन्मसंसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव सार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यस्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययापिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यन्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत् प्रभो भूतकृद् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुरे भूतादिर्निधिरव्ययः शाम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महासनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्मा मनुस्तोष्टाथवेष्टस्थविरो ध्रुवः आग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दना प्रभूतस्त्रीककुवधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमा अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वातिरच्युतः वृषा कपिरमे आत्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्या समात्मा संमिता समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवः अमृतः शाश्वतस्थाणुरिवरारोह महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षशुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्द्रष्ट चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः
अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशो रमोघः शुचिरुर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युति अनिर्देशवपुः श्रीमान् मे आत्मा महादृदृक् महेश्वासो महीभरिता श्रीनिवास सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिर्दमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभ प्रजापति अमृत्यु सर्वदृक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषोऽनिमिषस्रग्वी वाचस्पतिरुदारधि अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विशात्मा सहस्राक्ष सहस्रपाते आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वनिहिरनीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वधृ विश्वभुग्विभु सत्कर्ता सत्कृतः साधुरे जह्नुरे नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत्सुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधना वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वरधनो वर्धमानः विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिपिविष्ट प्रकाशना ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापना हृदस्पष्टाक्षरो मन्त्र चन्द्रां सुरभास्कर द्युति अमृतां सुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृतकान्ता कामकामप्रद प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपः सहस्रजितनन्तजिते इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुसो वृषः क्रोधः क्रोधकृतिकर्ता विश्वबाहुर्महीधर अच्युता प्रथिता प्राणा प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्ता प्रतिष्ठितः कन्दकन्दधरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुः रादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलसतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृदे महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमा समयज्ञो हविर्हरि सर्वलक्षणलक्षणीयो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्धि परमस्पष्टा तुष्टपुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः
वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदः प्रणवपृथु हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदाक्षिणः विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधन अनिर्भिन्नथविष्टो भुरे धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमा समीहनः यज्ञयुज्यो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुखदा सुहृदे मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापना स्ववसो व्यापी नैकात्मा नैककर्मकृदे वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद् धर्मी सदसाक्षरमाक्षरम् अभिज्ञाता सहस्रांशुरे विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृतिगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीराभूतभृतभोक्ता कपीन्द्रो भूरिदाक्षिणः सोमपोमृतपः सोमा पुरुजिति पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्ह सातोताम्पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमा आम्बो निधिरनन्तात्मा महोदधिसयुन्तकः अजो महार स्वाभाव्यो जितामित्रप्रमोदन आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमा महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुसेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधर वेदासाङ्गजितः कृष्णो दृढशङ्करसणो सुतः वरुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुरे दारुणो द्रविणप्रदा दिवि स्त्री सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः साम निर्वाणं भेषजं विषहे सन्न्यासा कृत्सम शान्तो निष्ठा शान्तिपरायणं शुभाङ्ग शान्तिदः स्रष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमताम्बरः श्रीधश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेया श्रीमालोकत्रयाश्रयः सोक्षसङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिसिन्न संशयः उदीर्ण सर्वतः चक्षुरनीशा शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशोधात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः
कामदेवः कामपाला कामिकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मणियो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मा विवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्जा महायज्ञो महाहवी ताभ्यस्तव प्रिया स्तोत्रं स्तुतितोतारणप्रियः पूर्णपूरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवस्थिरितकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुवना हविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो यदो श्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः तर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिरे दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्ति शताननः एकोनैकः सवः कः किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गसन्दनाङ्गलिः वीरः विषमः शून्यो धृता शिरसलसला अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृगे सुमेधा मेधजो धन्य सत्यमेधाधराधर तेजो वृषोदुतिधरः सर्वशस्त्राभृताम्बरः प्राग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभो सुलोचना अर्को वाजसनः शृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुराक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदा कुन्दर कुन्द परजन्य पावनो निलः अमृतां सुमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजे शत्रुतापना न्यग्रोधोदुम्बर सोत्थः साणुरान्ध्रनिषूदनः सह चाचिः सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद् भयनाशन अणुर्बृहत् कृशस्थूलो गुणभिन्निर्गुणो महान् आधृता स्वधृता स्वास्य प्राग्वंशो वंशवर्धन भारभृतिकथितो योगी योगी स सर्वकामदः आश्रमाश्रमणक्षमा सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होः प्रियकृत् प्रीतिवर्धन विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभो रविर्विरोचनः सूर्या सविता रविलोचन अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रज अनिर्विण्ण सदा मर्षि लोकाधिष्ठानमद्भुतः
सनातनः तमः कपिल कपिराप्ययः सोऽस्तिदा सोऽस्ति कृत्सोऽस्ति सोऽस्ति भुक् सोऽस्ति दक्षिणः अरौद्रा कुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिगः सप्तशः शिशिर शर्वरीकरः आक्रूरः पेशलो दक्षो दक्षिणक्षमिडाम्बरः विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तन उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीरेजितमन्युर्भयापः चतुरास्त्रो गभीरात्मा विदिशो व्याधिशो दिशा अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिरे भीमो भीमपराक्रमा आधारा निलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरोस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहन यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधन यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानसामगायनः देवकी नन्दन स्रष्टा क्षितीश पापनाशनः शङ्खभृन्नन्दकी चक्री सार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयान्नित्यं यस्यापि परिकीर्तयते नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रेह च मानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य क्षुद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी सार्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयते यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् बलरूपा गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धमुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यति तरत्यासु पुरुषः पुरुषोत्तमम् तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचिदे जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखं शान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौषचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विधृतानि महात्मनः
ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगति वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजो बलं धृति वासुदेवात्मकन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचारः प्रथमं परिकल्पते आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्मसः वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगाव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैक्षते पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम् हरि ओम तत्सद हरि ओम तत्सद हरि ओम तत्सदे। हरे कृष्ण। म आचार्य सुश्री गार्गी भारद्वाज। हजुरहरू सबैजनाले मेरो यो गार्गी चौलागा युट्युब च्यानलबाट लाइभ सुन्दै हुनुहुन्छ। हजुर सबैले सेयर पनि गरिदिनु होला, सब्सक्राइब गर्नुहोला, लाइक कमेन्ट गरिदिनु होला। अब एकैछिन गीता पाठ पनि श्रवण गरौँ। अब म मात्र आधी घन्टा लाइभमा बस्नेछु। हजुर सबैले यो दोस्रो अध्यायबाट गीता पाठ श्रवण गरौँ। ओम श्रीमद्भगवते गीता। ओम श्री परमात्मने नमः। सञ्जय उवाच तं तथा कृपयाभीष्टमश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैब्यं मासगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः। अर्जुन उवाच कथं भीष्ममहं संख्ये दृढं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेमयदि वा नो जयेयुः यानेव हत्वा न जिजीविषाम तेव स्थिता प्रमुखे